राजराजेश्वर्यष्टकम् अम्ब शाम्भवि उमा उमापार्वती काडी हैमवती शिवात्रिनयनी काचायनी भैरवी सावित्री नवयौवना सुभकरी प्रद, चित्रूपी परदेवता भगवती శ్రీరాజరాజేశ్వరీ అంబామోహిని ఆనంద ఆనందసాయి వాణి పల్లవ పాణి వేణుమురళి గాన గనప్రియోలి కళ్యాణి ముడురాజబింబవదనా ధూబ్రాక్ష సంహారిణి ఛిద్రూపీ పరదే ेवता भगवती श्रीराजराजेश्वरे अम्बानूपुररत्नकङ्कणधरी केयूरहारावळे जाती चम्पकवैजयन्ती लहरी ग्रैवयकैराजित वे वीणा वेणुविनोदमण्डितकर वीरासने वी संस्थिता चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बा रौद्रिणि भद्रकाळी बगला वैष्णवी ब्रह्माणि त्रिपुरान्तकी सुरनुता दे दीप्यमानो ज्वल चामुण्डा श्रितरक्षपोषजननी दाक्षायणी वल्लभी चित्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बाशूलधनुः कुसा कुसधरि अर्धे दुबिम्बादरे वाराहि मधुकैटभप्रशमनि वाणी रमासेविता मल्लज्जासुरमूकै च मदनी माहेश्वरी चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बासृष्टिभिनाशपालनकरी आर्याविसं शोभित गायत्री प्रणवाक्षरामृतरसपूर्णानुसन्धी कृता ओकारी विनुता सुतार्चितपद उद्दण्डदैत्यापः चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी हम्ब शाश्वत आगमादिविनुत महादेवत या ब्रह्मादिपिपीलिकान्तजननि या वै जगन्मोहिनी या पञ्चप्रणवादिरेभजननि या चित्कलामालिनी चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरे अम्बा पालितभक्तराजदनिशम् अम्बाष्टकं यः पठेत् अम्बालोककटाक्षवीक्षललितं चैश्वर्यमव्याहतम् अम्बा पावनमन्त्रराजपठनादन्ते च मोक्षप्रद चित्रूपी पर भगवती श्री राज इति श्री राजराजेश्वरी अष्टकम्